श्वेदेव आदिभिः पञ्चजन आदिर्जातत्वं तन्पतिर्विरनुवचे वादेवाः पुत्रे प्रातिरविद्वः हिरण्येः नाकङ्कृवाणः सुकृतस्य लोके तृतीये पृष्ठे अविरोचने दिवः आयुषं वर्षसर्वं कायको करोतिदं इदगं हिरण्यं वर्षस्वरेत्राय विशदादु माम यो शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिर्भूया सुशान्तिर्भवतु। ॐ श्रीमन्महागणाधिपतये नमः। ॐ शचीपुरुषाभ्यां नमः। ॐ विष्णुदेवताभ्यो नमः।